ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీ నమ శ్రీవల్లభ భావాష్టకం శ్రీవల్లభుడు అనగా లక్ష్మీనారాయణుడే స్థితికారకుడైన శ్రీవల్లభుడు పతి గతి మతి సర్వం తానై ఉన్నాడు మన జీవితంలో అడుగడుగున స్వామివారి స్మరణ ఎంతో ముఖ్యం ఆ స్వామిని దర్శించుకోవాలి స్మరించుకోవాలి ఆయన పాదాలను విడవకుండా ఉండాలి శ్రీవల్లభ భావాష్టకం కూడా స్వామి స్తోత్రాలలో ఒకటి దీనిని భక్తితో పఠించిన లేదా విన్న ఆ స్వామి అనుగ్రహం వలన సర్వం సిద్ధిస్తాయి అనడంలో సందేహం లేదు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ श्रीवल्लभभावाष्टकं पतिः श्रीवल्लभोऽस्माकं गतिः श्रीवल्लभः सदा मतिः श्रीवल्लभे ह्यस्तां रतिः श्रीवल्लभेस्तु मे वृत्तिः श्रीवल्लभायैव कृतिः श्रीवल्लभार्थिनी दर्शनं श्रीवल्लभस्य स्मरणं वल्लभप्रभोः तत्प्रसादसुमाघ्राणा मस्तु चिष्टरसाग्रहः श्रवणं तद्गुणानां हि स्मरणं तत्पदाब्जयोः मननं तन्महत्पस्य सेवनं करयोर्भवेत् तत्स्वरूपान्तरो भोगो गमनं तस्य सन्निधौ तदग्रे सर्वदास्थानं सङ्गस्तत्सेवकैः सदा तद्वार्ता तिरुचिर्निष्ठा भूयात् श्रद्धा तदेकसम्बन्धे विश्वासस्तत्पदाब्जयोः दास्यं तदीयमेवास्तु भूयात्तच्छरणाशयः मस्तके श्रीवल्लभोस्तु श्रुतितिष्ठतु वल्लभः अभितः श्रीवल्लभोस्तु सर्वं श्रीवल्लभो मम नमः श्रीवल्लभायैव दैन्यं श्रीवल्लभे सदा प्रार्थना श्रीवल्लभेस्तु तत्पदादीनता मम एतदष्टकपाठेन श्रीवल्लभः पदाम्बुजे भवेद्भावो विनायासं भक्तिमार्गवृतात्मनां पतिः श्रीवल्लभोऽस्माकं गतिः श्रीवल्लभः सदा मतिः श्रीवल्लभे हास्तां रतिः श्रीवल्लभेस्तु मे वृत्तिः श्रीवल्लभायैव कृतिः श्रीवल्लभार्थिनी दर्शनं श्रीवल्लभस्य स्मरणं वल्लभप्रभोः तत्प्रसादसुमाघ्राणा मस्तुच्चिष्टरसाग्रहः श्रवणं तद्गुणानां हि स्मरणं तत्पदाब्जयोः मननं तन्महत्त्वस्य सेवनं करयोर्भवेत् तत्स्वरूपान्तरो भोगो गमनं तस्य सन्निधौ तदग्रे सर्वदा स्थानं सङ्गस्तस्सेवकैः सदा तद्वार्ता तिरुचिर्निष्ठा भूयात् तद्वाक्यमात्रगा श्रद्धा तदेकसम्बन्धे विश्वासस्तत्पदाब्जयोः दास्यं तदीयमेवास्तु भूयात्तच्चरणाशयः मस्तके श्रीवल्लभोस्तु तिष्ठतु वल्लभः अभितः श्रीवल्लभोस्तु सर्वं श्रीवल्लभो मम नमः श्रीवल्लभायैव दैन्यं श्रीवल्लभे सदा प्रार्थना श्रीवल्लभेस्तु तत्पदादीनता मम एतदष्टकपाठेन श्रीवल्लभः पदाम्बुजे भवेद्भावो विनायासं भक्तिमार्गवृतात्मना इति श्रीहरिदासोदितं श्रीवल्लभभावाष्टकम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवानारायण नमोऽस्तु ते दे। सर्वं श्रीकृष्णार्पणमस्ति